शुभं जावानो विदते कुजग्माया अग्ने जिह्वा मानवाः सूरचक्षासो विचवेनो देवा अवसागमन्ये भद्रं कर्णेभ्यः शृणुयाम देवा भद्रं पश्येमाक्षभिर्याजतराः स्थिरैरङ्गैस्तुष्ट्वागुं सस्तानो भिर्व्यासे महि देवहितञ्जदायो शतमिन्नु शारदो अन्ति देवा यतरा नश्यकरा जय संतानो नाम पुत्रासो जत्रा पितारो भवन्ति मानो मदियारि रिक्तायुग्रन्थ देवरादितिरन्तरिक्षामादितिर्माता स पिता स पुत्राः विश्वे देवा आदितेः पञ्च जना आदितिर्जातमादितिर्जानितवाम्। हरि ओम महोदय। धन्यवाद। आगे। हाँ धन्यवाद। हाँ पर्याप्तम। ध्वनिः न आयाति महोदय, अतः पर्याप्तम उत्तमम्। भवान् अति उत्तमरीत्या सुमधुरवाण्या वैदिक मंगलाचरणं कृत्वा कार्यक्रमस्य शुभारम्भः कृतवान्। अस्मिन् एव क्रमे गणपति वंदना पश्चात् सरस्वती वंदना भवति। अतः सरस्वती वंदनार्थम अहं विमल दाते महोदयाम् आकारयामि। विमल दाते महोदय आगत्य सरस्वती वंदनां करोतु इति। ध्वनिः गच्छति वा? आं महोदय, सम्यक्तया गच्छति। हाँ, विमल दाते महोदय नास्ति? अस्तु। हाँ, अलका महोदया भवतीम् आकारयामि सरस्वती वंदनार्थम्। आं महोदय। नमो नमः सर्वेभ्यः। सरस्वती वंदना। या कुन्देन्दु तुषारहारधवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करप्रभृतिभिर्देवैः सदा वन्दिता सा मां पातु निःशेषजाड्यापः शुक्लां ब्रह्मविचारसारपरमाम् आद्यां जगद्व्यापिनीं वीणापुस्तकधारिणीमभयदां जाड्यान्धकारापहां हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदां। धन्यवादः महोदय। जी सुंदरम उत्तमम। बुद्धिप्रदां शारदां विद्याप्रदां शारदां श्री सरस्वत्यै नमः। अस्मिन् एव क्रमे संस्थान गीतिकायाम् आकारयामि। अंजलि महोदय भवती संस्थान गीतिका गायतु इति। नमो नमः सर्वेभ्यः। नमस्ते। संस्थान गीतिका। श्रुति सार भार विचार हारं ग्राहय प्रतिपलमलं निज संस्कृतिं जनमोहिनीं संवर्धयत् कविकुलकलं ऋषिमुनि महापुरुषा भूषित संस्कृतं जनयत् श्रुतं
संस्थानमेत जयतु भुवि उत्तर प्रदेश जमद्भुतम् वसुधादिकं कविकमनीय रचना सारकं गुणिमन्दिरम् भवभूति पंचम वेद भारत भाव भावन चंदिरम कवि कालिदास कला कलापम दर्शय कवि संश्रितम संस्थानमेत जयतु भुवि उत्तर प्रदेश जमद्भुतम् प्राकृत कवित्व विकासकम् मृदुपालिकाव्य विभावकम् पुरुषार्थ पथ संसर्जकम् प्रादेशिकम् गुरुदर्शकम् भाषा प्रसारण धर्मलीन बुध भावितम् संस्थानमेत जयतु भुवि उत्तर प्रदेश जमद्भुतम् योग प्रयोग पुरोहिता दिसुराष्ट्र वैभव रक्षकम् निद्रानिमीलितचक्षुषा धृतमेव नेत्र विमोचकम् साहित्यदर्शनमुक्ति नवीन कविगुण शोधकम् संस्थानमेत जयतु भुवि उत्तर प्रदेश जमद्भुतम् संस्थानमेत जयतु उत्तर प्रदेश जमद्भुतम्। धन्यवाद। नमो नमस्ते। धन्यवादः। ध्वनि न आयाति महोदय। म्यूट् अस्ति महोदय। ये विद्या वसुभूषिताः कुशलजा नीतौ रताः सर्वदा ये नूनं निज कीर्तिरस्म विभवैर्दिक्षु प्रकाशाङ्गताः तेषां चापि महात्मनां कृतधियां दासी परा दुर्लभा चेत्कन्या समवाप्यते किम परं दातः प्रसन्नः स्वयं दातः प्रसन्नः स्वयं। अस्मिन् एव क्रमे ध्वनि न आयाति महोदय। निवेदयामि भवती स्वागत गीतं कृत्वा महोदयस्य स्वागतं करोतु। हाँ महोदय, सर्वेभ्यो नमो नमः। महामहनीय मेधाविन् त्वदीयं स्वागतं कुर्मः। महामहनीय मेधाविन् त्वदीयं स्वागतं कुर्मः। गुरो गिर्वाण भाषाया त्वदीयं स्वागतं कुर्मः। गुरो गिर्वाण भाषाया त्वदीयं स्वागतं कुर्मः। दिनं नो धन्यतं मे तत् इयं मङ्गलमयी वेला। धन्यतं मे तत् इयं मङ्गलमयी वेला। इयं
स्वागतं कुर्मः न काश्चित् भावना भक्ति न काश्चित् साधनासक्ति न काश्चित् कुर्मः। नमो नमः। धन्यवादः। अति सुमधुरवाण्या उत्तमरीत्या भवती स्वगीतेन स्वागतं कृतवती, अतः पुनरेकवारं धन्यवादः। ये राजन् किमिदं त्वया निगदितं स्वर्गाधिके त्वत्परे संस्कृतरत्नादिभूषितं सुनितरां प्राप्तं ह्यनन्तं सुखं वत्स्यामो गतवासरे मृत्सदृक् पाकादितुष्टोदरा अन्यश्चाद्य चतुर्विधं सुललितं भोज्यं सुमित्रादिभिः। अस्मिन् एव क्रमे समागतानाम् अतिथीनाम् अभिनन्दनं वृत्तकथनं कर्तुं च अहं संस्थानस्य समन्वयकाः आदरणीयाः श्री दिव्यरंजन महोदयान् निवेदयामि। महोदयाः कृपया आतिथ्याः परिचयं कारयन्तु इति। हरि ओं। वंदे संस्कृतमातरम्। मानव हर्षस्य कालः कि उत्तर प्रदेश संस्कृत संस्थान माध्यमेन संचालितासु कक्षासु अद्य प्रेरणासत्रं समायोज्यते। अस्मिन् प्रेरणासत्रे अस्माकं समेषामपि प्रेरकत्वेन सम्माननीयाः डॉक्टर नरेंद्र कुमार पांडे, ये केंद्रीय विश्वविद्यालय हिमाचल प्रदेशस्य संस्कृति विभागे कार्यरताः सन्ति। अथ च अत्यन्तं संस्कृतप्रेमिणः संस्कृतमातुः सेवायां सदैव ये तत्पराः संलग्नाः च भवन्ति। अद्य महता सौभाग्येन तेषां सान्निध्यं वयं समीपे प्राप्स्यामहे। संस्थानपक्षतः अहं सर्वादौ तेषां हार्दं स्वागतं व्याहरामि। अस्माकं संस्थानस्य मान्याः निदेशकवर्याः, येषां निर्देशने संस्थानस्य सर्वाः योजनाः प्रचलन्ति, तेषामपि स्वागतं व्याहरामि। संस्थानस्य समेपि श्रद्धेयानाम् अधिकारिणाम् अकं योजना सर्वेक्षक महोदयस्यपि अहं हार्दं स्वागतं व्याहरामि। अथ च अत्र उपस्थितानां समेषामपि समन्वयकानां, येषां समन्वयने एताः कक्षाः सम्यक् रूपेण प्रचलन्ति, तेषां समेषामपि हार्दं स्वागतं व्याहरामि। अस्माकं संस्थानस्य सुयोग्याः श्रद्धेयाः समेपि प्रशिक्षकबान्धवः, येषां महता परिश्रमेण एषा कक्षा प्रचलति वा एतत् सत्रम् आयोज्यते, तेषामपि स्वागतम्। अथ च ये एतासां कक्षानां मूलभूताः मूलरूपेण सन्ति, यान् विना एतत् सत्रम् एताः कक्षाः न भवितुम् अर्हन्ति, तादृशाः अस्माकं साधनतत्पराः प्रयांशः विद्यार्थिनः, भवतां समेषामपि हार्दं स्वागतं व्याहरामि। अस्माकं संस्कृत उत्तर प्रदेश संस्कृत संस्थानम् अहर्निशं संस्कृत भाषायाः प्रचार प्रसारे विकासे च
संलग्नः भवति। सततम् एतत् एव चिन्तनं भवति यत् संस्कृतमातुः सेवायां कानि कार्याणि वयं कर्तुं शक्नुमः। तदनुगुणं बह्व्यः योजनाः प्रचलन्ति। योजनासु एषा योजना सम्भाषणकक्षाः ऑनलाइन माध्यमेन, पुनश्च गृहे गृहे संस्कृतम् अनया योजनया ऑफलाइन माध्यमेन छात्राणां विद्यालयेषु संस्कृत संभाषणस्य शिक्षा प्रदीयते। पुनश्च अस्माकं ग्रन्थाः संस्कृते सन्ति, तेषामपि पठनपाठनदृष्ट्या अन्याः कक्षाः प्रचलन्ति, यथा कर्मकाण्ड इत्यादि इत्यादि कक्षाः। ताः कक्षाः अपि ऑनलाइन माध्यमेन प्रचलन्ति। अथ च ये छात्राः संस्कृत विषयं स्वीकृत्य यूपीएससी परीक्षां लिखितुम् इच्छन्ति, तदर्थं सज्जां कर्तुम् इच्छन्ति, तेषां कृते अपि संस्थानपक्षतः निःशुल्कतया प्रशिक्षणस्य व्यवस्था क्रियते। एतत् सर्वमपि अतिरिच्य आवर्षं बहवः कार्यक्रमाः संस्थानमाध्यमेन आयोज्यन्ते। यथा कुत्रचित् संगोष्ठ्यः आयोज्यन्ते, कुत्रचित् संस्कृतसम्मेलनानि आयोज्यन्ते, अथवा यत् छात्रान् प्रोत्साहितुं प्रतियोगिताः आयोज्यन्ते। एतादृशानि अनेकानि कार्याणि संस्थानपक्षतः संस्कृतभाषायाः विकासाय क्रियन्ते। न अधिकं वच्मि। अद्य ये प्रेरकाः वर्तन्ते, पुनरेकवारं सर्वेषां हार्दं स्वागतं व्याहरन् स्वां गिरां विरमामि। धन्यवादः। धन्यवादः महोदयाः। प्रस्तुतिं वयं शृणुमः। तत् संस्कृतगीतार्थम् अहं सरिता शुक्ला महोदयाम् आकारयामि। सरिता शुक्ला महोदया। नमो नमः महोदय। सर्वेभ्यो नमो नमः। प्रकृत्या सुरम्यं विशालं प्रकामं, प्रकृत्या सुरम्यं विशालं प्रकामं, सरिततारहारे ललामं, सरिततारहारे ललामं निकामं, हिमाद्रे ललाटे पदेनैव सिन्धु, प्रियं भारतं सर्वथा दर्शनीयं, प्रियं भारतं सर्वथा दर्शनीयं, धनानां निधानं धराया प्रधानं, धनानां निधानं धराया प्रधानं, इदं भारतं देव लोकेन तुल्यम्, इदं भारतं देव लोकेन तुल्यम्, यशो यस्य शुभ्रं विदेशेषु गीतं, यशो यस्य शुभ्रं विदेशेषु
देशेषु गीतं प्रियं भारतं तत् सदा पूजनीयं प्रियं भारतं तत् सदा पूजनीयम् अनेके प्रदेशा अनेके च वेशाः अनेके प्रदेशाः अनेके च वेशाः अनेकानि रूपाणि भाषायनेकः अनेकानि रूपाणि भाषायनेकः परम यत्र सर्वभारतीः परम यत्र सर्वे वयं भारतीयाः प्रियं भारतं तत् सदा रक्षणीयं प्रियं भारतं तत् सदा रक्षणीयं वयं भारतीयाः स्वदेशं नमामः वयं भारतीयाः स्वदेशं नमामः परं धर्ममेकं सदा मानयामः परं धर्ममेकं सदा मानयामः तदर्थं वनं चार्पयामः तदर्थं धनं जीवनं चार्पयामः प्रियं भारतं मे सदा वन्दनीयं प्रियं भारतं मे सदा वन्दनीयं प्रियं भारतं मे सदा वन्दनीयं। धन्यवाद महोदय। धन्यवाद। प्रियं भारतं मे सदा वन्दनीयम् अत्युत्तमं सुन्दरम्। अस्मिन्नेव क्रमे अनुभवकथनार्थम् अहं सुरभि पाण्डेयम् आह्वयामि। सुरभि पाण्डे महोदय अनुभवकथनं प्रस्तौतु इति। जी महोदय। श्री गणेशाय नमः। सर्वेभ्यो नमो नमः। मम नाम सुरभि पाण्ड्या। अहं प्रयागराजे निवसामि। उत्तर प्रदेश संस्कृत संस्थानेन आयोजनामा सरल संस्कृत भाषा कक्षायाम् अहं पठामि। मह्यं यदा अहं प्रथमवारं ज्ञातवती एतादृशी योजना अपि चलति तदा अहम् ऑनलाइन पञ्जीकरणं कृतवती। पुनः मम समीपे सूचना आगता। अहं सूचनां दृष्ट्वा अहं पठितुम् आगतवती। यदा अहं प्रथमवारं कक्षां कृतवती तदा अहं ज्ञातवती यत्र संस्कृतभाषा बहु मधुरा भाषा अस्ति। यदा सरल संस्कृत सम्भाषण पठन् मम सखी दृष्टवती यदा उक्तवती अहमपि संस्कृत पठितुम् इच्छामि। पुनः सा अपि संस्कृतं पठनं प्रारब्धवती। इतोपि मम सख्या संस्कृत विहाय कोऽपि न रोचते। अतः अहं सर्वदा संस्कृत विषये एव चिन्तनं करोमि। अहं धन्यवादं करोमि उत्तर प्रदेश संस्कृत संस्थानाय कोटिशः धन्यवादं व्याहरामि। इतोपि अपि धन्यवादं व्याहरामि। पाठ एव संस्कृतं जगति सर्वमान्यं। नमो नमः। धन्यवादः। सुन्दरम् उत्तमं। पाठयेम संस्कृतं जगत् सर्वमानवान्। अस्मिन्नेव क्रमे अनुभवकथनार्थम् अंजु महोदयम् आकारयामि। अंजु महोदय अनुभवकथनं प्रस्तौतु इति। नमस्कारः सर्वेभ्यः। सर्वेषां स्वागतम्। अहम् अंजु मिश्रा अस्मि।
अहं रायबरेली जनपदे इन्द्रनगरे वसामि। संस्कृतकक्षायां संस्कृतभाषायाः ज्ञानं प्राप्तवती। अहं सर्वान् वदन् अतीव प्रसन्नः अस्मि यत् अहम् अस्मिन् भारतदेशे शिक्षितः इति अतीव सौभाग्यशालिनी अस्मि। अहं भवतां सर्वेषां कृते धन्यवादं ददामि। मम भाषा अस्मिन् कक्षायाम् अस्याः ज्ञानवृद्धि शिक्षकैः ज्ञानं प्राप्तवती। यस्य कारणात् अहं बहु प्रसन्नः अस्मि यत् अहं जगति सर्वाधिकं महान् अस्मि यत् भवन्तः मम कृते एतां भाषां पाठितवन्तः। कलियुगे अपि सतयुगे इव सद्भावेन आगत्य अस्मान् ईश्वरस्य विषये अवगतवती, यस्य कारणात् अहम् ईश्वरस्य आशीर्वादं प्राप्तुं समर्थः यत् मम देशस्य भारतस्य पुरातन विद्वांसः इव अनुभूतम्। अत्र शिक्षिकाः सद्भावेन सरलतया मनमोहकरीत्या पाठयन्ति। एकैकम् अक्षरम् आशीर्वादात्मकं पाठयन्ति। अत्र तु अहं संस्कारयुक्तं सुखं प्राप्तवती। अहं संस्कृतभाषायाः माध्यमेन गीता, रामायणं, भागवत इत्यादि पठितुं शक्नोमि। प्रचारं प्रसारं वयं सर्वे मिलित्वा कुर्मः। एषा अस्माकं दायित्वम् अनुभवः च अस्ति। अत्र अपि धन्यवादस्य समयः आगतः, अतः अहं धन्यवादः करोमि। पठतु संस्कृतं, वदतु संस्कृतं। धन्यवादः। सुन्दरम्। अस्मिन्नेव क्रमे संस्कृतगीतार्थम् अहम् अंशिका तिवारीम् आह्वयामि। अंशिका तिवारी महोदया। अस्तु, नास्ति, अग्रे चलामि। यस्य वयं प्रतीक्षा रतः सः समयः आगतम् अस्माकं मध्ये, अतः साक्षात् अहं महोदयम् आकारयामि। वासो यस्य समस्तजीवननिधौ संस्कृताङ्करे भूषणं, यस्यास्ते हृदकौस्तुभं शिविमूलं, यस्यास्ति लक्ष्मीर्वसे वाणी, यस्य नन्दः सदा वन्दते, तस्मै लोकविभूषणाय भवते किं देयस्मद्विधौ, किं देयमस्मद्विधौ। अस्मिन् एव क्रमे अहं ध्वनि न आयाति महोदय। एते महोदयाः सहायकाचार्यपदे संस्कृतविभागे केन्द्रीय विश्वविद्यालय हिमाचल प्रदेशे कार्यरताः सन्ति। अतः महोदयान् निवेदयामि, महोदया स्ववचोभिः अस्माकं सर्वेषां सिञ्चयन्तु इति। आदरणीयः नारेन्द्र पाण्डे महोदयाः। सर्वेभ्यः नमस्कारः। ध्वनि आगच्छति? आयाति। ये संस्कृत संस्थानेन सञ्चाल्यमानाः याः कक्षाः सन्ति, तासां कक्षानाम् अत्रे विद्यमानाः अध्यापकाः सन्ति। सुश्री मीना कुमारी भगिनी, पूजा वाजपेयी भगिनी, सुधीर पांडे महोदयः, विष्णु कुमार महोदयः, अपि च अस्मिन् कर्मणि संलग्नाः सर्वेपि ये अधिकारिणः सन्ति, येषां समेषां प्रत्यक्ष सहयोगेन एषा योजना चलति। संस्थानस्य निदेशकवर्याः तान् सर्वान् प्रणम्य धन्यवादान् आह्वातुं व्याहरन् कतिचन वाक्यानि वदामि। विशिष्य अत्र ये एतासु कक्षासु भागं
ऊढवन्तः शिक्षार्थिनः सन्ति तैः कोरोना कृते धन्यवादः ज्ञापनीयः। किमर्थं? यद्यपि सा एका महती समस्या आसीत्, जीवने कदापि नागच्छेत् इति वयम् ईश्वरं प्रार्थयामः, किन्तु कोरोना कारणतः एषा आभासीय सद्यस्क व्यवस्था अस्माकं समेषां पुरतः समागता। एषा ऑनलाइन व्यवस्था आगता, अतः वयं सर्वे सुदूर क्षेत्रे भिन्न भिन्न प्रदेशे विभिन्नेषु जनपदेषु एव न अपितु भारतात् बहिः विदेशेषु निवासं कुर्वाणाः वयं गृहे सुखेन उपविश्य संस्कृत भाषायाः अध्ययनं कुर्वन्तः स्मः। इदं कोरोना कारणतः संभवम् अभवत्। अतः अस्माभिः कोरोना निमित्तं धन्यवादः ज्ञापनीयः। वयम् अत्र संस्कृत संभाषणं पठितवन्तः। पुनः अस्माभिः शिक्षकाणां निमित्तमपि धन्यवादः ज्ञापनीयः। यतोहि यावत् अहम् अवगच्छामि एताः याः केवलम् एषा कक्षा एव न अपि च उत्तर प्रदेश संस्थानेन सञ्चाल्यमानाः अनेकाः शताधिकाः कक्षाः चलन्ति। एतासु कक्षासु ये पाठयन्ति अपि च ये पठन्ति निःशुल्क कक्षाः सन्ति। अत्र शिक्षार्थिभिः शुल्कं न दातव्यमस्ति। शुल्कम् एकमेव अस्ति, केवलं समयदानं, स्वस्य इच्छायाः प्रकटीकरणम्। अतः यथा अद्य एते सर्वे अनुभवकथनं कृतवन्तः, अनेन एवं प्रतीयते यद् अद्य कक्षायाः सम्भवतः समापनम् अस्ति। तर्हि अस्मिन् अवसरे एतैः सर्वैः अस्माभिः एकः संकल्पः स्वीकरणीयः यत् अस्माकं गुरवः यत् अस्मान् पाठितवन्तः एकमेव शुल्कमस्ति यत् वयं यत् पठितवन्तः, यद् अस्माभिः अधिगतं तस्य आजीवनं तया भाषया सम्भाषणं करणीयं। केवलं सम्भाषणम् एव न करणीयम्, अपि तु यावत् वयं जानीमः तस्य यथा अत्र शिक्षकाः एते सर्वे अस्मान् पाठितवन्तः, तथैव वयमपि निःशुल्करूपेण ये समाजे विद्यमानाः संस्कृत अनुरागिणः संस्कृत पठिसवः सन्ति तान् वयं शिक्षिष्यामः। एषः एव संकल्पः स्वीकरणीयः। एतदेव अस्माकं एतेषां सर्वेषां शिक्षकाणां प्रति कृतज्ञता कर्तव्यं वा अस्ति। केवलं वयं स्वशिक्षकस्य निमित्तं प्रशंसावाक्यानि वदामः, तेन किं शिक्षकाः तदैव प्रसन्नाः भविष्यन्ति यदा वयं यद् एतैः पाठितम् अस्ति तस्य वयं शिक्षणं करिष्यामः, पाठनं करिष्यामः। उत्तर प्रदेश संस्कृत संस्थानेन यथा आरंभे दिव्यरंजन महोदयः उक्तवान्, तथैव अनेके कार्यक्रमाः संस्थानेन क्रियमाणाः सन्ति। काले काले अनेकाः योजनाः सञ्चाल्यमानाः सन्ति। विविधानि उपक्रमाणि क्रियमाणानि सन्ति। सर्वेषाम् एकमेव उद्देश्यमस्ति यत् संस्कृत भाषा जनभाषा भवतु। जनानां हृदये संस्कृत भाषा तिष्ठेत्। जनाः सरलतया संस्कृतेन सम्भाषणं कर्तुं सिद्धाः भवेयुः। अतः एषा योजना प्रायः केभ्यश्चित् वर्षेभ्यः
सञ्चाल्यमाना अस्ति। एतासु तादृश्याः सन्ति याः पूर्वतः सञ्चाल्यमानाः सन्ति, किन्तु एषा या भाषाशिक्षणस्य योजना अस्ति एषा केभ्यश्चित् वर्षेभ्यः सञ्चाल्यमाना अस्ति। अस्याः योजनायाः माध्यमेन लक्षाधिकाः जनाः अद्यावधि भाषाभ्यासं कृतवन्तः। बहवः भाषाभ्यासं कृत्वा अन्यान् अपि भाषां शिक्षन्तः सन्ति। अतः एतदर्थम् उत्तरप्रदेशस्य सामान्याः मुख्यमन्त्रिणः, संस्थानस्य सर्वेपि अधिकारिणः, अपि च अस्याः योजनायाः ये आधारभूताः सन्ति, येषां कारणतः एषा योजना वास्तविक स्वरूपम् आप्नोति, ते सर्वेपि शिक्षकाः वन्दनीयाः स्तुत्यर्हाः सन्ति। संस्कृतभाषायाः महत्त्वस्य विषये सम्प्रति कथनस्य आवश्यकता नास्ति। केवलम् अहम् उदाहरणद्वयं त्रयं वदामि। अस्माकं मनसि भवति संस्कृतं वर्तमानसमये तु आङ्ग्लभाषायाः प्रभावः अस्ति, संस्कृतेन किं भविष्यति। तर्हि अस्माकं सर्वेषां हस्ते मोबाइल फोन अस्ति। भिन्न भिन्न कंपनी मोबाइल अस्ति, सैमसंग अस्ति, एप्पल अस्ति, +1 अस्ति, किन्तु एकं विवो फोन अस्ति, विवो कंपनी। विवो फोन कंपनी मध्ये यदि भवतः हस्ते विवो फोन अस्ति तर्हि भवन्तः स्वस्य मोबाइल यन्त्रस्य भाषा संस्कृतं कर्तुं शक्नुवन्ति। तत्र एकः विकल्पः अस्ति, ऑप्शन अस्ति। तथैव वयं धनं निष्कासयितुम् एटीएम समीपं गच्छामः। यदा वयं तत्र गच्छामः, तत्र एटीएम कार्ड स्थापयामः, तत्र पृच्छति भवान् कया भाषया भवान् उत्तरम् इच्छति। तत्र हिंदी आगच्छति, आंग्लम् आगच्छति, किन्तु एक्सिस बैंक एटीएम यदा भवन्तः गच्छन्ति तत्र संस्कृतस्य विकल्पः अस्ति। तृतीयम्, इदानीं यदा संस्कृत सप्ताहः आरब्धः तदा एक्सिस बैंक जनाः एकम् ऐड आरब्धवन्तः, प्रचारः आसीत् तेषां। सोशल मीडिया ये चालयन्ति ते जानन्ति। तत्र इदानीं वयं सर्वे जानीमः, प्रतिदिनम् अस्माकं पासवर्ड हैक भवति, कदाचित् फेसबुक अकाउंट हैक भवति, कदाचित् ईमेल हैक भवति। अतः ते संस्कृत पासवर्ड आरब्धवन्तः। तेषां भिन्न भिन्न वीडियो आगतमस्ति, तेषां प्रचारः अस्ति, तेषां कथनमस्ति। यदि वयं स्वस्य पासवर्ड तस्य संस्कृत पासवर्ड स्थापयामः तर्हि अस्माकं कोऽपि हैक कर्तुं न शक्नोति। चतुर्थम्, अस्मासु बहवः फेसबुक चालयन्ति। फेसबुक मध्ये एकं पेज अस्ति अमूल संस्कृतम्। अमूल विषये वयं जानीमः। अमूल दुग्धम् आगच्छति, दधि आगच्छति, तस्य क्रीम आगच्छति, भिन्न भिन्न तेषां उत्पादनानि सन्ति, प्रोडक्ट्स् सन्ति। तैः अमूल जनैः फेसबुक मध्ये अमूल संस्कृत नाम्ना एकं पेज आरब्धमस्ति। तत्र यदि भवन्तः फेसबुक मध्ये सर्च करिष्यन्ति, अन्वेषणं कुर्वन्ति, तर्हि प्रतिदिनम् अमूल जनाः एकं संस्कृत पोस्ट कुर्वन्ति। मित्राणि, उदाहरणानि अनेकानि सन्ति, किन्तु कथनस्य अभिप्रायः अस्ति अमूल जना भवतु, विवो फोन जना भवतु, एक्सिस बैंक जना भवतु, एते सर्वे अपि व्यापारिणः सन्ति। एतेषां सर्वेषां संस्कृतेन सह कोऽपि सम्बन्धः नास्ति, किन्तु एते सर्वे एतत् जानन्ति समाजे जनानां तादृशी एका शक्तिः अस्ति। ये दूरवाणी उपयोगं कुर्वन्ति, दुग्धस्य उपयोगं कुर्वन्ति, वित्तकोशं गच्छन्ति, तादृशानां संस्कृतज्ञानां महती शक्तिः अस्ति, संघटनम् अस्ति। अतः एतान् सर्वान् आकृष्टुं
एतैः एते सर्वे उपक्रमाः क्रियमाणाः सन्ति। अतः वयं ये संस्कृतं पठन्तः स्मः वयं केवलम् अङ्गुलीगणनीयाः न स्मः, अल्पाः न स्मः। अस्माकं महती शक्तिः अस्ति। अतएव एतैः सर्वैः स्वस्व व्यापार क्षेत्रेपि संस्कृतम् एते आनयन्तः सन्ति। अतः अधिकम् अवसरे अस्मिन् अहं पुनः अन्ते भवन् यावत् जानन्ति तावत् समीपे विद्यमानान् जनान्, बालाः भवतु, महिलाः भवतु, पुरुषाः भवतु, वृद्धाः भवतु, छात्रावासे भवतु, ग्रामे भवतु, मन्दिरे भवतु, क्रीडा क्षेत्रे भवतु, पार्क मध्ये भवतु, यत् दो पंच 10 अपि जनाः मिलन्ति, कृपया पाठयन्तु। यतोहि विद्या व्यय कृते नित्यम्। भाषायाः विषये उच्यते तरणाभ्यासा मुखे तरणाभ्यासा जले भाषाभ्यासा मुखे। अतः भाष्यते सा भाषा। यदि वयं प्रतिदिनं सम्भाषणं न कुर्मः, न पाठिष्यामः, तर्हि एषा भाषा अस्माकं मुखे स्थायीरूपेण न गुरुऋणरूपेण यत् ऋणमस्ति ततः मोचनम्, अपि च व्यय कृते वर्धते नित्यम् अस्याः सूक्तेः सार्थकत्वं तदैव भविष्यति यदा वयं यत् पठितवन्तः तत् पाठयामः। अतः अन्तिमे मां ये अत्र आहूतवन्तः तान् सर्वान् ज्येष्ठान् अपि च शिक्षक बान्धवान् धन्यवादं ज्ञापयन् अहं स्ववाचां विरमामि। यतोहि अद्य विश्वविद्यालये अस्मि, कक्षायाः समयः अपि अस्ति। अतः नमस्कारः। धन्यवादः महोदयायै। कनककुण्डलया मणिगण्डितया जघनदेशनिवेशितवीणया अमरराजपुरेश्वर कन्यया तव यशो विमलं परगीयते, तव यशो विमलं परगीयते। अवश्यमेव संस्कृत वदामः, पठामः। अत्र महोदयेन उक्तं यथा धनं न लगते, निःशुल्कमस्ति। अतः वयं सर्वे अवश्यमेव संस्कृतं पठामः, अन्यान्य अपि प्रेरयामः। आगच्छन्तु उत्तरप्रदेश संस्कृत संस्थान ऑनलाइन माध्यमेन गृहे उपविश्य वयं संस्कृतं पठामः। एषः अवसरः पुनः कदाचित् न मिलिष्यति। बहु धन्यवादः महोदय। अस्मिन् एव क्रमे धन्यवाद ज्ञापनार्थम् अहं मीनाकुमारी महोदयाम् आह्वयामि। मीनाकुमारी महोदयः समागतेभ्यः अतिथिचरणेभ्यः धन्यवादनं ज्ञापनं करोतु इति। धन्यवादाः। सर्वेभ्यो नमो नमः। पाठयेम संस्कृतं जगति सर्वमानवान्, प्रापयेम भारतं सपदि परम वैभवम्, सपदि परम वैभवम्। उत्तर प्रदेश संस्कृत संस्थानेन ऑनलाइन प्रशिक्षण पाठ्यक्रम निर्माण योजनायाः अंगत्वेन संचालितानां प्रथम द्वितीय स्तर संस्कृत भाषा शिक्षण कक्षाणां माध्यमेन प्रेरणा सत्र कार्यक्रमाः आयोज्यते। कार्यक्रमे अस्मिन् भवतां सर्वेषां हार्दं स्वागतम् अभिनन्दनं च करोमि।
अद्य अस्माकं सौभाग्यं यत् संस्कृतस्य परम विद्वांसाः अत्र समागताः सन्ति। तेभ्यः समागतेभ्यः हिमाचल प्रदेशे स्थिते केंद्रीय संस्कृत विश्वविद्यालये संस्कृत विभागे सहायकाचार्येभ्यः तथा च संस्कृत भारत्याः पूर्व संगठन मंत्रिभ्यः विविध शास्त्र मर्मज्ञेभ्यः अस्य कार्यक्रमस्य मुख्य वक्तृभ्यः डॉक्टर नरेंद्र कुमार पांडे महोदयेभ्यः हार्दं धन्यवादं विज्ञापयामि। सत्रस्य प्रेरणादायकेभ्यः अस्मत् संरक्षकेभ्यः मान्य निदेशकेभ्यः विनय श्रीवास्तव महोदयेभ्यः हार्दं धन्यवादं विज्ञापयामि। संस्थानेन संचालितायाः समग्र संभाषण योजनायाः यः पर्यवेक्षकं करोति तस्मै योजना सर्वेक्षकाय श्रीमन्तः भगवान सिंह चौहान महोदयाय हार्दं धन्यवादं विज्ञापयामि। समग्रं प्रशिक्षणं येषां नेतृत्वे सम्पाद्यते तादृश प्रशिक्षण प्रमुखेभ्यः सुधीष्ट कुमार मिश्र महाभागेभ्यः हार्दं धन्यवादं विज्ञापयामि। योजना समन्वयने कक्षा प्रबंधने प्रशिक्षक प्रबंधने च निरन्तरं निरतेभ्यः प्रशिक्षण समन्वयकेभ्यः श्री धीरज मैठाणी, श्री दिव्यरंजनः, सुश्री राधा शर्मा इति एतेभ्यः हार्दं धन्यवादं विज्ञापयामि। सत्र संचालने सहकृतवदेभ्यः पूजा वाजपेयी, विष्णु कुमार पाठकः, सुधीर पांडेयश्च इति एतेभ्यः हार्दं धन्यवादं वितनोमि। कार्यक्रमे मंगलाचरणं, गीतिका, प्रतिभा प्रदर्शनम् इति एतेषु ये भट्टाः तेभ्यः शिक्षार्थिभ्यः अन्येभ्यः उपस्थितेभ्यः योजनायाः प्राणभूतेभ्यः शिक्षार्थिभ्यः अन्य सामाजिकेभ्यः च हार्दं धन्यवादं विज्ञापयामि। पौनःपुन्येन पुनरेकवारं सर्वेभ्यः सादरं धन्यवादाः। जयतु संस्कृतं, वदतु भारतं। नमो नमः। धन्यवादाः महोदयायै। यः वादं कृतवती ताः अहं धन्यवादं वितनोमि। अस्मिन् एव क्रमे शान्ति मंत्रार्थम् अहं पूजा वाजपेयी महोदयम् आकारयामि। महोदया शान्ति मंत्रं कृत्वा कार्यक्रमस्य अन्तिमं कारयतु इति। धन्यवादः महोदय। नगरे नगरे ग्रामे ग्रामे विलसतु संस्कृतवाणी, सदने सदने जन जन वदने जयतु चिरं कल्याणी। सत्यशील सौंदर्य समीरा ज्ञान गिरागति धारा, छल छल कल कल प्रवहत निश निश पावन संस्कृत धारा। ओम सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शान्तिः शान्तिः शान्तिः। धन्यवादः। नमस्कारः सर्वेभ्यः। पुनर्मिलामः। धन्यवादः महोदयायै। सूचनार्थं सुधीर कुमार पांडे महोदयम् आकारयामि। सूचनां दत्त्वा कार्यक्रमस्य विश्रामं कारयतु इति। हरि ओम सर्वेभ्यः नमः। एषा लिंक अद्य आसीत्, एषा केवलम् अद्य कार्यक्रमस्य कृते आसीत्। स्वतः स्वां स्वां कक्षायाः लिंक उपरि प्रवेशं कुर्वन्तु इति अहम् उक्त्वा धन्यवादं विरमामि। एषा कार्यक्रमः बहु
सम्यक् रूपेण विष्णुमहोदयः कारितवान्। धन्यवादः महोदय। धन्यवाद महोदय। धन्यवादः सर्वे। गन्तुं नमो नमः शक्नुवन्ति। सर्वेभ्यो नमो नमः। धन्यवादः सर्वेभ्यो नमो नमः। सर्वेभ्यो नमो नमः। सर्वेभ्यो नमो नमः। धन्यवादः। पुनर्मिलामः। धन्यवादः। नमो नमः। जी नमो नमः सर्वेभ्यो नमस्कार। हरि ओम। सर्वे जनाः गच्छन्तु। लेफ्ट